गणनान् त्वा गणपतिं हवामहे कविं कवीनामुपश्रावस्तमम् मुपमश्रावस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतानि शृण्वन्नोतिभिः सीदसाधानम् ॐ श्रीमहागणपते नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्र्यावतु। ॐ श्रीमहासरस्वते नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। स्वादिष्ठया मधिष्ठया पवस्व सोमधाराय इन्द्राय पातावे सुतः रक्षोः विश्वचर्षणिरभियो निमयो तं द्रुणा सदस्तमासादत् वरिवो धातामो भौममिष्टो वृत्रहन्तामः पर्षिराधो मघोनाम् अभ्यर्षमहानां देवानां वीतिमन्धासा अभिवाज्य मुतश्रवाः त्वामच्चाचरामस्तदिधर्थं दिवे दिवे इन्दो त्वेन आशसः पुनाति ते परिसृतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमन्वे समर्य गृह्णन्ति योषनो दश गृह्णन्ति योषनो दश सुसारः पार्वे दिवि तमीमिन्वन्त्यग्रुवोधमन्ति भाकुरं धृतिं त्रिधातु वारणं मधु अभीममज्ञातश्रेणन्ति धेनवश्विषुं सोममिन्द्राय पातावे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघाचामं हते पवस्वदेव वीरति पवित्रं सोमरं ह्या इन्दमिन्द्रो वृषावीश आवच्च स्वमहिप्सरो वृषेन्दोद्युम्नवत्तमः आयोनिं धर्नसि साधः अदुक्षतप्रियं मधुधारा सुतस्य वेदसाः अपो वासिष्ठसुक्रतुः महान्तं त्वामहीरण्वापो अर्षन्ति सिन्धावः यद्गोभिर्वासयिष्यसे समुद्रोऽप्सुमामृजेविष्टम्बोधरुणो दिवः सोमः पवित्रे अस्मयो अचिक्रददृशा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते गिरस्तैन्दरो जाता गिरस्तैन्दरो जासाम् ओजासामर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भासे तन्त्वामदाय गृह्वायो लोककृत्नमेमहे तव प्रशस्तयो महीः अस्मभ्यामिन्दविन्द्रैर्मध्वः पवस्वधाराय पर्जन्यो वृष्टिमाङ् इव घोषा इन्दोंशास्य स्वसावा दशावुत आत्मा यज्ञस्य पूर्यः एष देवो अमर्त्यः पर्णवीरिव दीयते अभिद्रोणान्यासदम् एष देवो विपाकृतो तिह्वरां सिधावति पवामानो अदाभ्यः एष देवो विपन्युभिः पवामानर्तायुभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्याशूरो यन्नेव सत्त्वाभिः पवामानस्य शासति एष देवो राथर्यति पवामानो दशस्यति आविष्कृणोति भगवनम् एष विप्रैरभिष्टोतोपो देवो विगाहते ददध्रत्वानि दाशुषे एष दिवं विधावति तिरोर्जां सिधाराय पवामानः कणिकरत् एष दिवं व्यासारतिरोर्जां सस्प्रेतः पवामानः स्वद्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे हर्षति एष वस्य पूर्वव्रतो जज्ञानो जनियन्निशाः धाराया पवते सुतः सना च सोमजेशी च पवामानमहिश्रवाः अथानो वस्या संस्कृति सना ज्योतिस्सना स्वार्विश्वा च सोम सौभाग अथानो वस्या संस्कृति सना दक्षापतक्रतुमुपा सोममृदोजहि अथानो वस्या संस्कृति पवीतारः पुनीतन सोममिन्द्राय पातावे अथानो वस्या संस्कृति त्वं सूर्येणाभा
विराजत वक्रत्वात् वोतिभिः अथा नो वस्या संस्कृति तवक्रत्वात् वोतिभिर्जोऽप्यश्रेम सूर्यम् अथा नो वस्या संस्कृति अभ्यर्षस्वायुध सौमद्युपर आसुम्रीम् अथा नो वस्या संस्कृति अभ्यार्षानापच्युतो रेम समत्सु सासैः अथा नो वस्या संस्कृति त्वां यज्ञेराविवधं पवामान विधर्मणि अथा नो वस्या संस्कृति रैनश्चित्रमश्मिनविन्दो विश्वायुमा भर अथा नो वस्या संस्कृति समिद्धो विश्वतस्पतिः पवामानो विराजति प्रीणन्विशाकनिकरत् तनूनपात् पवामान शृङ्गे शिशानो हर्षति अन्तरिक्षे नराराज नोर्षति अन्तरिक्षे नराराजत ईलैन्यः पवामानो रेर्विराजति द्युमान् मदोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवामानस्त्रिनरिः देवेषु देवैयते उदादैर्जाते बृहद्भारो देवीर्हिरण्यैः पवामानेन सुष्टुताः शिशुल्पे बृहति मही पवामान विषण्यते नक्तोषासा नो नक्तोषासा न दर्शते उभादेवार्तक्षासा होता अर्तक्षासा होता उभादेवार्तक्षासा होता रादेव्या हुए पवामान रादेव्या हुए पवामान इंद्रवर्षा भारती पवामानस्य सरस्वती लामहि मन्नो यज्ञमागामन्ति स्रो देवी सुपेशासा तुष्टारमग्रजाङ्गोपां पुरो यावा माहुवे इंद्रेन्द्रवर्षा रिपवाम इंद्रवर्षा ऋषा वृषा रिपवामानः प्रजापति वनस्पतिं पवमानमध्वासमन्ति धाराय सहस्रावर्षं हरितं राजामानं हिरण्मयं विश्वे देवास्वयं हिरण्ययं विश्वे देवा स्वाहा तं पवमानस्य आहुत स्वाहा कृतिं पवमानस्याघाता वायुर्बृहस्पतिः सूर्योऽग्निरिन्दः सजोषासा मन्द्रया सोमधाराया वृषा पवस्वदेवयोः अव्यो वारेष्वस्मयो अभित्यं मध्यं मदमिन्दविन्देतिक्षर अभिवाजिनो अर्वाता अभित्यं पूर्यं मदं सुवानो अर्षपवित्रा अभिवाजामुतश्रवाः त्वा अभिवाजामुतश्रवाः अनुद्रप्सासेन्दाव आपो न प्रवता आसरन् पुनाना इन्द्रामाशिता मत्यामिवाजिनं वृजन्ति योषानो दश वने मत्यामिव वाजिनं वृजन्ति योषानो दश वने क्रीडन्तमत्यामिं तङ्गोभिर्षाणं रसम्मदाय देववीयते देववीयते सुतम्भरा देववीतये सुतम्भराय संसृज देवो देवाय धारयेन्द्राय पवते सुता वयो यतस पीपयात् आत्मा यज्ञसरं ह्याशश्वानः पावते सुता प्रत्यन्निपाति काव्यम् एवापूर्णान इन्द्रैर्मदं मधिष्ठवीतये गुहाचिद्दशगिराः असग्रमिन्दाः पता धर्मन् तस्याश्रियाः विधानास्य योजानं प्रधारामद् अग्र्यो महीरपो विगाहते हविर्हविष्टुमन्द्याः प्रेजो वाचो अर्घ्यो वृषावा चक्रदध्वने सत्माभिसत्यो अध्वरः पर्यत्काव्या कविर्रुम्नावसानो अर्षाति स्वर्वाजी शासति पवमानाभिस्पृतो वृषो राजे वसीदति यदि मिन्नन्ति वेदसाः अव्यो वारे परिप्रियरिर्वणे सुसीदति रेभो वानुष्ठते मति स्वायुमिन्द्रामश्विना आयुमिन्द्रामश्विना साकं मते न गच्छति ऋणायो अस्य धर्माभिः आमित्रावरुणा भगं मध्वः पवन्त ऊर्मयाः विधानास्य शक्माभिः अस्मभ्यं रोदिशिरैर्मध्वो वाजस्य सातये श्रवो वसु निसन्दितम् एते सोमाभिप्रेमिन्द्रस्य कामाक्षन् वर्धन्तो अस्य वीर्यं पुनानासच्च मूषतो गच्छन्त वायुमश्विना तेनो धान्तु सुवी
वीर्यम् इन्द्रस्य सोमराजसे पुनानो हार्दि चोदया तस्य योनिमासदं मुचन्ति त्वादक्षिपो हिन्वन्ति सप्तधीतयः अनुविप्रामादिशो देवेभ्यस्त्वामदायकं श्रेजानवति मेष्याः सङ्गोभिर्वासयामसि पुनानः कलशेष्वावस्त्राण्यर्षो हरिः परिगव्यान्यव्यत मुखो नापावस्सुनो देवी श्वापत्युषाः इन्दोसकाय मावेश वृष्टिन्दिवस्परिस्रवद्युम्नं प्रेतव्याधि सो न सोमभृत्युजाः तुक्षासन् त्वामइन्दापीतं सर्विदं त्वामि वयमिन्दापीतं सर्विदं भक्षीमहि प्रजामिषुं परिप्र्यादिवः कर्वयांसि नप्त्योऽर्थः स्वानो यात् कविक्राथो प्रप्रक्षयाय पन्यासे जनाय दुष्टो अध्रुये वीत्रसचनिष्ठया ससो निर्मात्रा शुर्जातो जाते ससो निर्मात्रा शुर्जातो निर्मात्रा शुचिर्जातो जाते आरोचेत महान् महीरेता वृथा ससप्ततीतिभिर्ऋतो नद्यो जिन्नदध्रुवाः या एकमक्षीवा वृधो ताभिसन्तमश्रितं हे युवानमागाधो इन्दोमिन्दतो व्रते अभिवह्निरमत्य सप्त पश्यति वावाहि हृदेवीरातिर्पयत् अवाकल्पे पुनस्तमा अवाकल्पेषु नः पुमस्तमां सोमयोऽद्या तानि पुनानजङ्गनः नूनो व्यासेन वीयसे सूक्ताया साधया पतः भर्तनवद्रोचया रुचः भवामानमैश्रवो गामश्वन्रासि वीरवत् सनामेधां सना स्वाहा प्रस्वानासोऽर्थाय वार्वन्तो न श्रावस्य वाः सोमासोराये अक्रमो हिन्वानासोऽर्थाय वदधन्विरेकपस्त्योः भरासक्कारिणामिव राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जते यज्ञान् सप्तधातृभिः परिस्वानास इन्दावो मदाय बर्हणागिरा सुतार्षन्ति धारा आपानासो विवस्वातो जन्तोषु सौभगं सूरान्वन्वितन्वते अपद्वारामतीनां रत्नारिन्नन्तिकारवाः वृष्णो रसायवाः समीचीनासा आस्ते होतार सप्तजामयः पदमेकस्य पिप्राथा नाभानाभिन्नादादे चक्षुषित्सूर्यस्य च कवेरपत्यमाधूहे अभिप्रियादिवस्पतमध्वरिभिर्गुहायतं सूरः पश्यति चक्षासा उपास्मै गायता नरः पवामान एन्दावे अभिदेवाङ्ग्यक्षते अभिदेमधूनापयोत्थर्वाणो शिश्रयो देवं देवाय देवयो सनः पवस्वशङ्गवे शञ्जनाय शमर्वाते शम्राजन्नोषादीभ्यः बभ्रवेणुस्वतापसे रुणायादिविस्पृशे सोमाय घातमच्युता अस्तच्युते भद्रेभिस्तं सोमं पुनीतन मतावाता मधु नमसेदुपासीदधत्नेदभिश्रेणीतन नमसेदुपासीदधत्नेदभिश्रेणीतन इन्दुमिन्द्रे दुधातन अमित्राविचर्षणि पवस्वशोमशङ्गवे देवे पवस्वसोमशङ्गवे पवस्वसोमशङ्गवे देवेभ्योऽनुकामकृत इन्द्राभ्योऽनुकामकृत देवेभ्योऽनुकामकृत देवेभ्योऽनुकामकृत देवेभ्यो अनुकामकृत इन्द्राय सोमपाताय मदाय परेष्ठिते मनुश्चिन्मनासस्पतिः पवामानसवीर्यं ह्रीं सोमरिणः इन्दुमिन्द्रेण नो युजा सोमासक्रमिन्दावस्तार्तस् इन्द्रेण नो युजा
इन्दविन्द्रेर्नो युजा सोमासग्रमिन्दावस्तुतार्थस्य साधने इन्द्राय मधुमत्तमाः अभिप्रानुषतगावो वत्सन्नमात्राः इन्दं सोमस्य पीतये मदच्चुक्षेति साधने सिन्दोरोर्मा विपश्यत् सोमो गौरे अतिष्ठितः दिवो नाभाचक्षणो यवारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वान्तः पवित्रायिथा तमिन्दुः परेशश्वजे प्रवाचमिन्दोर्ष्यति समुद्रस्यादिविष्टपि जिन्वन्कोशम् अधिष्ठितं नित्यस्तोत्र वनस्पतिर्धीनामन्तस्ता बर्दुगाः हिन्वानो मानुषायुधा अभिप्र्यादिवस्पता सोमो हिन्वानो अर्षति विप्रसिद्धाराया कवेः आपामानधाररें सहस्रावत्सरम् अस्मे इन्दो स्वाभुवं सोमः पुनः न अर्षति हरिः ओम्।